ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम श्री परमात्मने नमः। अथ श्रीमद् भगवद्गीता अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन क्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु देव्याश विशालबुद्धे पुल्लारविन्दादय पत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसशानूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं भीष्मद्रोणतटजयद्रथदला गान्धारनीलोत्पला शल्यग्राहवती कृपेणवगिनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनवर्धिनी सोतीर्णा खलु पाण्डवैरननदी कैवत्य केशवः पाराशर्यवसः सरोजममलं गीतातकन्दोत्कटं नानाज्ञानगकेशरं हरिकदा लम्बोदनाबोधितम् लोके सज्जन षट्पदैरगरहः ते पीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रध्वंसिन श्रेयसे मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। गीता शास्त्रमिदं पुण्यं यः पठेत् हृदयः पुमान् विष्णो पदमेवाप्नोति भयाशोकादिवर्जितः। गीत्याध्ययनशीलस्य प्राणायामं परस्य च नैव सन्निहि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नादं दिने दिने चकृतीदाम्बसिस्थानं संसारमलनाशनम्। गीता सुहिता कर्तव्या किमन्यै शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मात्मिनिःसृता भारतामृत सर्वस्वं विष्णो वक्त्रात्मिनिःसृतं गीता गङ्गोत्तकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावः दोक्ता गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महते एकं शास्त्रमिदं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं सुपाङ्गं लक्ष्मीकान्तं कमलनयनै योगिभृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदः सन्वन्दिदिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः
जानवस्थित तत्कतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्तव विष्णुसुरनरगणाः देवाय तस्मै नमः इति गीता ध्यानं सम्पूर्णम्। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे गुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवासैव किम कुर्वद सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढन् दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पक्षैतां पाण्डुपुत्राणाम् आचारमगतिं समुं यूढां त्रिपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराडच्च कृपदच्च महारथाः दुष्टकेतुसेकिनतानः काशीराजच्च वीर्यवान् पुरुजित् कुन्दिभोजच्च सैवच्च नरपुङ्गवः युधामन्युच्च विक्रान्तः उत्तमौजा च वीर्यवान् सौभद्रो द्रुपदेयाक्ष सर्व एव महारथाः अस्माकं विशिष्टाये तानि बोधत् विदोत्तम नायका मम सैन्यस्य सञ्जातं तत् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदस्तिस्तदैव च अन्ये च बहुवा शूराः मदत्ते यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं ततस्माकं बलं भीष्मापि रक्षितं पर्याप्तं त्वितमेतोष्देशाम् अलं भीमापि रक्षितम् अयनेषु स सर्वेषु यदा भागमवस्थिताः भीष्मे वा प्रक्षन् भवन्तः सर्व एव हि दस्य सञ्जनयन् हर्षं कुर्वन्तः पितामहः सिंहनादौ विनद्योषैः सङ्गन्दत्मौ कृता भवान् ततः सङ्गच्छ पेर्यच्छ पनवानको मुखाः सहैसैवाप्यहन्यन्त सा सप्तस्तु मूलोऽभवन् ततः स्वेदैर्हयैर्युक्ते मतिस्यन्दने स्थितौ माधवः पाण्डवः सैव दिव्यो सङ्गौ प्रदक्मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दत्मौ महाशङ्गं भीमकर्मा विगोदरः अनन्दविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेशासाः सिहन्दी च महारथः धृष्टद्युम्नो विराडश्च तत्यकिच्छा व्रजादिदः त्रिपदो द्रौपदेयाक्ष सर्वसपृथिवीपते सौभद्रश्च महाबाहु सङ्गान् दद्मु पृथक् पृथक् सहोषधातराष्ट्राणां सकृदयानुव्यधारयन् नवश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा दातराष्ट्रान् कविध्वजः प्रवृत्ते शस्त्रसम्पाते तनूरुद्यम्य पाण्डवः
ऋषिकेशं तदा वाक्यम् इदमाह महीपदे। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युता यावदो निरिषेऽहं योद्धुं कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्तिष्यमानान् वेक्षेऽहं यैर्येतेऽत्र समागताः दातराष्ट्रस्य दुर्बुद्धेः युते प्रियचिकीर्षवः। सञ्जय उवाच एवं मुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमादाः सर्वेषां च महिषिताम् उवाच पार्थ वत्सैता समवेतान् कुरुन्निति तत्र पश्यन्ति सिद्धान् पार्थः पितॄन् पितामहाः आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सुधीं स्थिताम् स्वसरां सुकृतस्यैव सेनयोरुभयोरपि तान् समीक्ष्य च कौन्तेय सर्वान् बन्धुनवस्थितान् कृपया परयाविष्टाः विषीतन्निदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीतन्ति मम गात्यानि मुखं च परिशुष्यति वेपतुच्छ शरीरे मे रोमहर्षश्च जायते गाण्डीवं रंसते हस्ता सचैव परिदक्ष्यते न च शक्नोम्यवस्थातुं प्रमादीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनं माहवे हवे न कैंषु विजयं कृष्ण न च राज्यं सुखानि च हिंनो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोः सुखानि च तैमेव स्थिता युक्ते प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्राः तदैव च पितामहाः मातुला सुसरा पौत्राः शाला सम्बन्धिनस्तथा हेतानहन्दिमिच्छामि कन्तोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नु मही कृते निहत्य तातराष्ट्रान्नः का प्रीतिर्यक् जनार्दन पापमेवत्र ये तस्मात् अद्वैतानाथदायिनः तस्मात् नाशाहं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वननं हृदि कथं हत्वा सुहीनं श्याम माधव यद्यप्येदेन पश्यन्ति लोभो वगत्सद सदा कुलेक्षिरदन् दोषं मेत्रन् रोषेच बाधकम् कदन्नज्ञामस्माभिः पापादस्मात् निवर्तितुम् कुलक्ष्य कृतन् दोषं प्रपश्यन् जनार्दन कुलक्ष्य प्रणश्यन्ति कुलधर्मात् सनातनः धर्मे नस्ते कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवत् कृष्ण प्रवृत्तुच्यन्ति कुलस्त्रियः
त्रिषु दुष्टासु वर्षेण जायते वर्णशङ्करः शङ्करो नरः एव कुलज्ञानं कुलस्य च वदन्ति पितरो येषां लुप्तपिण्डोदक्रियः दोषैरेधैः कुलज्ञानां वर्णशङ्करकारकैः उत्सात्यन्ते जातिधर्माः कुलधर्माः उच्चन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासाः भवतीत्यनुशुश्रुम अहो पदमगत्पापं कर्तु व्यवस्थिता वयं यत्राजसुखलोपेन हन्तुं स्वजनमुच्यताः यदि मा प्रतिकारम् अस्त्रं शस्त्रपाणयः तातराष्ट्राणि हन्युस्तु तन्मे क्षेमधरं भवत् एष मुक्ता जनाः सञ्जय उवाच एवं मुक्ता जनाः साङ्ख्ये रथोपस्थ उभाविशतु विसृज्य शशरं चापं योगासौ विघ्नमास्नः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोः नाम प्रथमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। अर्जुन उवाच तन्तता कृपयाविष्टम् अस्तु पूर्णाकुलेक्षणम् विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यम् आस्महमभात नैदद्वै उपपद्यते श्रोत्रं हृदय दौर्बल्यं जगोतिष्ठ परन्तप कदं अर्जुन उवाच कदं भीष्ममहं साङ्ख्ये द्रोणं च मधुसूदन इषिविप्रतियोत्सामि भूजाः वरिसूदन गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुं पैक्षमभिह लोके हत्वात्मां तु गुरुनिहैव उञ्जीय भोगान् प्रदिक्तान् न चैतन्वित्मत्कदरन्ये गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेवा हत्वा न जिजीवेषामः देवस्थितप्रमुखे धातराष्ट्राः कार्पण्यदोषोपहस्तवभावः पृच्छामि मित्वान् धर्मसम्मूढसेताः यत्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यद्देहं साधिमान् त्वं प्रपन्नम् न हि पृच्छामि ममात्नुज्ञात् यच्छोगमुच्चो न इन्द्रियाणाम् अवाप्य भूमावत्नवृत्तं राज्यं सुरानभिघाधिपत्यम् सञ्जय उवाच एवं उक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः
श्रीभगवानुवाच असोच्यनन्वसो सत्त्वं प्रज्ञावादां स भाषसे गदासु न गतासु स नानुशोसन्ति पण्डिताः न त्वेवाहं जातिनासं न त्वन्ये मे जनादिवाः न चैव न भविष्यामः सर्वे व्यमतः परम् देहिनोऽस्मिन् यदा देहे कौमारै यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुच्यते मात्रा स्वत्साद् कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः सांस्थितिः भारत यं हि नव्यन्येते पुरुं पुरुषशव समदुःखसुगन्धीरं सोमृतत्वय कल्पते नासतो विद्यते भावः नाभावो विद्यते सदः उभयोरपि दृश्योत्तः स्वनयो तत्त्वतस्सिभिः अविनाशिन्तु तद्वित्ति येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कच्चित् कर्तुमर्हति अन्धवन्ध इमे देहाः नित्यस्योदस्य शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत येन वेति हन्तारं यत्नैनं मन्यते हदम् उभौ द्वौ न विजानीतः नायं हन्ति न हन्यते नायते मर्यते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यन्ते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येनमजमव्ययं कथं स पुरुषः पार्थ गङ्गादयति हन्दिकम् वासांसि दीनानि यदा विहाय नवानि गृह्णानि नरपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि सह्यानि नवानि देहि तैनं चिन्तन्ति सहस्राणि नैनं दगति भावः न चैनं क्लेदयन् यापः न सोऽहयति मारुतः अचेत्योऽयमदक्योऽयम् अक्लेद्यो जोष्य एव च न च सर्वगतस्थाणुः असलोऽयं सनातन अव्यक्तोऽयमसिद्ध्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदित्वैनं नानुशोचितमर्हसि अत्यैनं नित्यजातं नित्यं वा मन्यसे मृदं तथापि त्वं महाबाहो नैवं शोचितमर्हसि जातस्य हि कृत्वो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितमर्हसि अव्यक्तादीनि भूतानि व्यक्तकन्मत्यानि भारत अव्यक्तनिधनानि एव तत्र का परिदेवना आचार्यवत् पतति कच्चिनेनम् आचार्यवत् वदति तदैव सन्यः आचार्यवत् चैनमन्यः शृणोति श्रुत्वाप्येन वेद न चैव कचित् देहि नित्यमवत्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि
न त्वं शोषितुमर्हसि स्वधर्मभिसावेक्ष्य न विकम्पितुमर्हसि धर्म्याति युक्तश्च श्रेयेत् क्षत्रियस्य न विद्यते यदृच्छाय सोपपन्नं स्वर्गद्वारमभावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युक्तमीदृशम् अतस्त्वमिमं धन्यं सङ्ग्रामं न करिष्यसि तस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिहिंसा विभूतानि कथयिष्यन्ति देव्ययाम् सम्भावितस्सा कीर्तिः मरणादतिरिच्यते भयात्रणाद् वरदं मन्स्यन्ते त्वं महारथाः येषां तत्त्वं बहु मन्दः भूता यास्यसि लाघवम् अवाच वादां च बहून् वदिष्यन्ति वाहिदाः तस्य तव सामर्थ्यं ततो दुःखतरन्नुहीम् हतो वा प्राप्स्यसे स्वर्गं जित्वा वा मोक्षसे महीम् तस्मा उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युक्ताय युष्यस्व नैवं पापमाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धियोगे दुविमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं सुहास्यसि नेहा विक्रमणासोऽस्ति प्रत्यवायो न विद्यते स्वमप्यस्य धर्मस्य हरायते महतो भयात् यास्यात्मिका बुद्धिः के हे गुरुनन्दन बहुशाखाख्यानन्दस्य बुद्धयो व्यवसायिनाम् यामिमां पुष्पिता वाचं प्रवदन् विविभस्थितः वेदारदाः पार्थ नान्यतस्तीदिवर्तिनः कामात्मानः स्वर्गपराग जन्म कर्म फलप्रदां क्रिया विशेष बहुला भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां दयावहृदते तसां व्ययसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्या विषया वेदाः नित्रैगुण्यो भवर्जुन निद्वन्द्वो नित्यसत्पदः नित्योगक्षेम आत्मवान् यावानाथ उद्भानो सर्वदा सम्प्लुदोतके तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफले हेतुभुः मा ते सङ्गोऽस्त्वकर्मणि योगस्तत्पुर्कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यो समुद्भूत्वा समद्वयोः उच्यते दूरेण घवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छ कृपाणां फलहेतव मुक्तियुक्तो जगादीह उभे कृत सुस्कृते तस्मात् योहाय युष्यस्व योः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि
बलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा देमोहं कलिलं बुद्धिर्व्यतितरिष्यति तथा गन्धासि निर्वेदं सुरेदव्यस्य श्रुतस्य च हृदि विप्रतिपन्नाते यतस्तस्यदि निश्चला समाधवच्छला बुद्धिः तथा योगमवाप्स्यसि अर्जुन उवाच हृदयप्रज्ञस्य का भाषा समाधिस्तस्य केशव सिद्धिः किं प्रभाषेत किमासीतौ व्रजाहिम् श्रीभगवानुवाच प्रजाः दीयता कामान् सर्वान् पात मनोगतान् आत्मन्येवात्मना दुष्टः हृदयप्रज्ञास्तदोच्यते सुखेष्वनुद्विग्नमनाः सुखेषु विदस्पृहः वीतराः भयात् क्रोधः शीतधिर्मुनिरुच्यते यः सर्वत्र न विस्नेहः तत्तत्प्राप्य सुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरदौ सायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निविद्यते यथा दुःखभिः कौन्तेय पुरुषस्य विवस्थितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीद मत्परः वसयियस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता जायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सैजायते कामः कामात् क्रोधोऽपि जायते क्रोधात् भवति सम्मोहाः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानि इन्द्रियैस्तरन् आत्मवद्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हनिरस्योऽप्यजायते प्रसन्नचेतसो बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयदशान्तिः असन्तस्य कुतः सुखम् इन्द्रियाणां विसरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्मात् तस्य महाबाहो निरुहितानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्या प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणानमश्चलप्रतिष्ठम् समुद्रमप्रविशन्ति यत्ते यत्त्वन्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यत्सर्वान् पुंसंसरति निःस्पृहः निर्ममो निरहङ्कारः
न शान्तिमधिगच्छति एषा भ्राम्गी स्थितः पार्थ नैनां प्राप्य समुच्यति स्थितौ यया मन्दकालेऽपि ब्रह्मनिर्वाणं पृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तं किं कर्मणि घोरे मां नियोजयसि केशव यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे ततेकौ वद निश्चित्य येन श्रेयोऽहमप्नुयाम् श्रीभगवान् वाच लोके विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्मणामनरम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कच्चिच्छनमपि जातु तिष्ठत्य कर्म कृते कार्यते ह्यवशः कर्म सर्व प्रकृतिदैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मतन् इन्द्रियात्मा विमूढात्मा मित्रा शास्त्रस्य उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतोऽर्जुन कर्मेन्द्रिय कर्मयोगम् असक्तश्च विनिश्यते नियतं कुरु कर्म त्वं कर्मज्ञयोग्य कर्मणः शरीरयात्रभिक्षात् पिच्यते न प्रचित्यो धर्म पिच्यते कर्मणः यज्ञात् कर्मणो यत्र योगोऽयं कर्मबन्धनः ततः तं कर्म कौन्तेय मुक्तसङ्गसमाचर सग यज्ञा प्रजा कृत्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यत्वं येषवोत्तिष्ठत् कामतुके देवान् भावयतानेन देवा भयन्तुवः परस्परं भवयन्तः श्रेयः परमवाप्यताम् इष्टान् भोगान् विवो देवाः तस्मान्ते यज्ञभाविताः तये तत्ना प्रदायैभ्यः यो भुङ्क्ते शन एव च यज्ञासिष्ठासिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः कुञ्जते देत्वगं पापाः ये पच्यन्त्यात्मकारणात् अन्नात् भवति भूतानि पर्जन्यादसम्भवः यज्ञात् भवति पर्जन्यः यज्ञात् कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माचर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्ययज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयदीयः अघायु इन्द्रिया रामः मोहं पात स जीवति यस्त्वात्मरति एव स्यात् आत्मतृप्तस्य मानवः
आत्मन् एव च सन्तुष्टः तस्य कर्मण्य विद्यते नैव तस्य कृते नार्थः न कृते नेह कश्चन न चास्य सर्वभूतेषु कच्चिद्व्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्यसरन् कर्म परमाप्नोति पुरुषः कर्मणैः संसिद्धिम् अनास्थिता जनाकादयः लोकसङ्ग्रहमेवापि सम्पद्यन् कर्तुमर्हसि यद्यदा सरदि श्रेष्ठः दत्तदेवेदरो जनः सयत् प्रमाणं कृते गुरुते लोकस्तदनुवर्तते न मे पातस्य कर्तव्यं त्रिषु लेखेषु किञ्चन नानवाप्यमवाप्तव्यं वर्त एव च कर्मणि यतिश्च हन्वर्तेयं जाते कर्मण्य तन्द्रिसः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वसः उच्छिदेयुरिमे लोकाः कर्म्यं कर्म सेद्धम् शङ्कारस्य च कर्तास्यम् उपहन्यामि मा विभजग सक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत पूज्यान् विद्वांस्ततः सक्तः सिहिषुर्लोकसङ्ग्रहः न बुद्धिभेदं जनायेन् अनाज्ञनं कर्म संगिनां शोचयेत् सर्वकर्माणि विद्वान् युक्तः समासरन् प्रवृत्ते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तथैव वित्ति महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न संख्यते प्रकृतेर्गुणसम्मूढाः सञ्जन्ते गुणकर्मसु धन कृष्णविदे मन्ता कृष्ण भिन्न विशालयेत् मयि सर्वाणि कर्माणि सन्न्यास्यात्मसेतस निराशीर्निर्ममो भूत्वा युध्यस्व विगातस्वरः एमे मदमिदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये तदप्यशूयन्तः नानुतिष्ठन्ति मे मदम् सर्वज्ञानविमूढां तान् वितीर्णस्तान् सेतसः ते श्रुतं श्रेष्ठते श्वासः भ्रष्टो ज्ञानमामपि प्रकृत्यैः यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ त्रयो न वयमागच्छते यास्य परिपन्दितौ श्रेयां स्वधर्मो विगुणः परधर्मा सनुष्ठिता सधर्मो निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं सरति पुरुषः अनिच्छन्नभिवाक्येन बलाद् दिव्यनियोजितः
श्रीभगवान् वाच काम एष क्रोध एषः रजो गुणसमुद्भवः मगासनो महापाप्मा विद्येन मिग वैरिणम् धूमेन व्रियते वह्निः यथा दर्शो मनो न च यतोल्बेनावृतो गर्भः तथा तेनमावृतम् आवृतं ज्ञान ममेदेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणालेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयन् एतः ज्ञानमावृत्य देहिनम् तस्मादमिन्द्रियान् यादौ नियम्य भरतर्षभ पाप्मानं व्रजियेज्ञं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परान् याहुः इन्द्रियाप्ये परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं युक्तोऽप्य परं बुद्ध्वा संस्तभ्यात्मानमात्मना जगीर्षतुर्षं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।